चन्द्रप्रभं चन्द्रमरीचिघोरं चन्द्रं द्वितीयं जगतीवकान्तं वन्देऽभिवन्द्यं महतां ऋषीन्द्रं जिनं जितस्वान्तकषायबन्धम् यस्याङ्गलक्ष्मी परिवेशभिन्नं तमसमोरेरिवरश्मिभिन्नं नाशबाह्यं बहुमानसञ्च ध्यानं प्रदीपातिशयेन भिन्नम् स्वपक्षसौस्तीत्यमदावलिप्ता वाक्सी अनादैर्विमदा बभूव प्रमादिनो यस्य मदार्धगण्डा गजा यथा केसरिनो निनादे सर्वलोके परमे स्थितायाः पदं बभूवाद्भुतकर्मतेजः अनन्तधामाक्षरविश्वचक्षु समन्तदुःखक्षयशासनश्च स चन्द्रमाधौ व्यकुमूर्वतीनां विपन्नदोषार्थकलं कलेभः व्याकोशवाङ्यायमयोगमालः भूयात् पवित्रो भगवान् मनो मे भूयात् पवित्रो भगवान् मनो मे भूयात् पवित्रो भगवान्